यत्पदां घोरुहध्यानविध्वस्ताशेषकल्पषः वस्तुतावुपयातोऽहम्यामुने यन्नमामितम् यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणायमेनेऽस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिम्। श्रीमद्गीताभाष्ये द्वितीयः अध्यायः, तत्र सप्तविंशः श्लोकः। जातस्य हि ध्रुवो मृत्युः, ध्रुवं जन्म मृतस्य च, तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि। पुनरपि अर्जुनमेव युद्धाय प्रोत्साहयन् आत्म अनात्म विवेक आधारेणैव उपदिशति। हे अर्जुन, यः परम उत्पन्नः तस्य मृत्युः ध्रुवः। जातस्य मृत्योः ध्रुवः, ध्रुवो नाम निश्चितः, निश्चप्रचं निश्चप्रचं येन जन्म प्राप्तं सः समुत्पन्नो भवत्येव, नष्टो भवत्येव। मृतस्य च, यः परं मृतवान् सः मरणं प्राप्तस्य तु जन्म अपि निश्चितम्। अतः जन्ममृत्युसरणिः, जन्ममृत्युचक्रमिदम् अपरिहार्यम्। जनिरस्ति चेत् मरणं, मृतश्चेत् पुनर्जनिः। एतज्जन्ममरणचक्रं सततम् अनुवर्तते। इदमपरिहार्यम्, अनिवार्यमपि, चलत्येव इदम्। अतः अपरिहार्ये अर्थे त्वं शोचितुं नार्हसि। शरीरस्य अस्य जन्ममरणादिकम्, आत्मनः अस्य जन्ममरणादिकं निश्चितं सततं भवति। अतः एतस्मिन् विषये शोकः न कार्यः। पाण्डुपुत्ररूपेण त्वमिदानीं समुत्पन्नः, करोति च युद्धं, धृतराष्ट्रपुत्ररूपेण च इमे सर्वेऽपि समुत्पन्नाः, कुर्वन्ति च इमेऽपि सर्वेऽपि युद्धं। युद्धस्य अन्ते नष्टाः अपि भवन्ति,
नष्टाश्च इमे पुनः अग्रिमे जन्मनि अन्यत्र योन्यादिकमवाप्य समुत्पन्नाः अपि भवन्त्येव। अतः एतद्विषये शोचितुं नार्हसि, शोकं माकृथाः। उत्पन्नस्य विनाशो ध्रुवः अवर्जनीयः उपलभ्यते। उत्पन्नस्य विनाशः ध्रुवः निश्चितः अवर्जनीयः, तथा विनष्टस्यापि जन्म अवर्जनीयम्, नष्टोऽपि पुनः जन्म प्राप्नोत्येव। कथमिदमुपलभ्यते विनष्टस्य उत्पत्तिः, नष्टः कथमुत्पद्यते इति कदाचित् स्यात् तदर्थं वक्ति। सत एव उत्पत्त्युपलब्धेः असतः च अनुपलब्धेः। नष्टः कथमुत्पद्यते, यदस्ति तदेव खलु उत्पद्यते, असतः उत्पत्तिर्नास्ति। अयमविद्यमानः अविद्यमानस्य उत्पत्तिः कथम्? सतः तु उत्पत्तिर्भवति, असतः तु न भवति खलु। सदेव जायते, असन्न जायते। अतः वक्ति उत्पत्तिविनाशादयः सतो द्रव्यस्य अवस्था विशेषाः। सतः एव उत्पत्तिविनाशादिकं भवति। मृदस्ति अतः मृदा घटः भवति। अविद्यमानया मृदा किं घटो भवितुमर्हति वा? न, विद्यमानः एव जनिं प्राप्नोति, न तु अविद्यमानः। तन्तुना घटः उत्पद्यते, यतोहि तन्तुरस्ति विद्यमानेन तन्तुना घटः कार्यः सम्भवति, अविद्यमानेन तु न। उत्पत्तिविनाशादयः सतो द्रव्यस्य अवस्थाविशेषाः कथं? तन्तुप्रभृतीनि द्रव्याणि सन्ति एव रचनाविशेषयुक्तानि पटादीनि उच्यन्ते। सतः एव उत्पत्ति, किं तन्तौ पटे तन्तुः नास्ति? यदि पटे तन्तुः न भवति तर्हि अयं पटः इति व्यवहारार्होऽपि न भवति। यतोहि तन्तूनां रचनाविशेषः एव पटः। तन्तुः ओतप्रोतरूपेण यदा संवलितं भवति तदानीं पटः भवति। अतः पटे कार्ये तन्तुः कारणम् अस्त्येव। अतः विद्यमानस्यैव उत्पत्तिः, अविद्यमानस्य न। पटे तन्तुरेव नास्ति तर्हि तन्तुभ्यः घटः पटः कथं भवति? एवम् अविद्यमानमेव भवति चेत् तन्तुभ्यः घटोऽपि भवेत्। अतः कार्यं कारणम् इति चेत् यत् कार्ये विद्यमानं तदेव भवति, असत् न भवितुमर्हति। परन्तु केचन असत्कार्यवादिनः कार्ये एतत् नास्ति इत्येव वदन्ति। यदि तन्तुः घटे पटे वर्तते, पटे वर्तते तर्हि तन्तुरूपेणैव स्यात् तत्, न तु पटरूपेण, परन्तु पटरूपेण वर्तते। पटेन आच्छादनं भवति, किं तन्तुना भवति? न भवति। यथा घटः वर्तते, घटेन जलाहरणं भवति, परन्तु घटस्य पूर्वावस्थायां विद्यमानेन मृत्पिण्डेन जलाहरणं भवति वा? न भवितुमर्हति। अतः असतः एव उत्पत्तिः इति ते
सांख्याः अतः असत्कार्यवादिनः असत्कार्यवादिना अपि एतावदेव उपलभ्यते कार्यम असत् इत्येवं रूपेण यो यो यः परं वदति तत्कृतेपि अस्य तन्तोः कार्ये पटे उत्पत्तिः अङ्गीकार्या एव विद्यमानत्वम् अङ्गीकार्यमेव सत्वम् नहि तत्र तंतु संस्थान विशेष अतिरेकेण द्रव्यांतरं प्रतीयते यतोहि पटे किं प्रतीयते इति चेत् तंतुः एव प्रतीयते तंतवः एव वर्तन्ते परन्तु तंतुः विभिन्न क्रमेण वर्तते अत्र कुत्र पटे विभिन्न क्रमेण वर्तते अतः आच्छादनं कर्तुं शक्नुमः यदि तंतुरूपेणैव भवेत् तदानीम् अनेन आच्छादनं न भवति अतः आच्छादनं भवितुं योग्यत्वेन रूपेण तंतूनां विशेष वृत्तिव्यवस्था कथं ओतप्रोतरूपेण एकः तंतुः ओतरूपेण भवति अपरः तंतुः प्रोतरूपेण भवति एवं परस्परं परस्परं एवं रूपेण संयोगं प्राप्य तन्तवः एव वर्तन्ते अतः तन्तुविशेषसंस्था तन्तुसंस्थानविशेषमन्तरेण अन्यत् किमपि अत्र न उपलभ्यते अतः तन्तवः एव पटाः कथं विशेषसंस्थानादिना विशिष्टाः यतो हि घटे अपि मृदेव उपलभ्यते मृद्विना अन्यत् किमपि न उपलभ्यते मृन्नास्ति चेत् घटोपि न भवति मृत् वर्तते परन्तु मृत् एकक्रमेण वर्तते पूर्वं पिण्डावस्थायामासीत् इदानीम् अवस्था भिन्ना एकव्यवस्थितव्यवस्थया सह पिण्डः एव घनीभूतरूपेण व्यवस्थितरीत्या कम्बुग्रीवादिमदाकारेण सह वर्तते अतः जलानयनं शक्यम् यथा तन्तूनां विभिन्नव्यवस्थया स्थितिः एव पटः अतः आच्छादनं शक्यं तथा अतः वक्ति न हि तत्र तन्तुसंस्थानविशेष अतिरेकेण अन्यत् किमपि द्रव्यान्तरं प्रतीयते अपि तु तन्तुरेव प्रतीयते इत्यर्थः अतः सतः एव तत्र कार्यं कारणं सदैव तत्र वर्तते अतः सत्कार्यवादः असत्कार्यवादं ये वदन्ति तैरपि कारणस्य कार्ये सत्वं कथमपि तिरोहितं कर्तुं न शक्यते तदपि अग्रे उपपादयति कारकव्यापारनामान्तरभजन व्यवहारविशेषाणाम् एतावता एव उपपत्तेः तन्तुः भिन्नसंस्थानरूपेण व्यवस्थितव्यवस्थया अत्र भवति अतः तन्तोः कार्यम् अन्यत् पटस्य कार्यम् अन्यत् एवं तन्त्वस्थायां तन्तुशब्देन व्यवहारः इदानीं पट इति नाम तन्तोः कार्यम् अन्यत् पटस्य कार्यम् अन्यत् अतः कार्ये कारणं विद्यमानमेव किञ्चित् भिन्नव्यवस्थया भवतीति कृत्वा तेन पूर्वं नामापि अस्मिन् न भवति अन्यनाम भवति पूर्व यत् कारकव्यापारः आसीत् तद्भिन्नकारकव्यापारः अत्र भवति यथा अयं पटः
तस्य पूर्वावस्था तंतुअवस्था तंतुना तंतुभिः समुत्पन्नः पटः यदा च तंतुभिः पटः भवति तदानीं पटे तंतवः एव वर्तन्ते परन्तु संस्थान विशेषेण वर्तन्ते यथा तंतुअवस्थायाम् आसन् तथा न काचन व्यवस्था भिन्न रूपेण भवति ओतप्रोतादि रूपेण अतः भिन्न व्यवस्थया अयम् तंतु विशेषः एव वर्तते अत्र अतः पट इति उत्कीर्तितो भवति पूर्वं तंतुः इति उत्कीर्तितः आसीत् एवम् अत्र कारकव्यापारः आच्छादनं पूर्वं तंतुअवस्थायां कारकव्यापारः आच्छादनं न भवितुम् अर्हति अतः वदति सत्कार्यवादः अङ्गीक्रियते चेदेव कारकव्यापारनामान्तरभजनव्यवस्था भवितुमर्हति न च द्रव्यान्तरकल्पनायुक्ता पटः तन्त्वपेक्षया अन्यद्रव्यं नास्ति पटः तन्तुरेव एतत् सर्वथा भिन्नं द्रव्यं न तन्त्वापेक्षया सर्वथा भिन्नं द्रव्यं नास्ति तन्तुरेव पटः यदि तन्त्वपेक्षया पटः सर्वथा भिन्नं तर्हि तन्तुभ्यः सर्वथा भिन्नमेव खलु उत्पद्यते पटोऽपि उत्पद्यत न उत्पद्यते तन्तुना पटः एव उत्पद्यते अतः वक्ति कारकव्यापारनामान्तरभजनव्यवहारविषयविशेषाणाम् एतावता एव उपपत्तेः न त न च द्रव्यान्तरकल्पनायुक्ता कुतः अतः उत्पत्तिविनाशादयः सतो द्रव्यस्य अवस्थाविशेषः अतः उत्पत्तिविनाशादिकं यद्यपि वर्तते तत् सतः एव द्रव्यस्य अवस्थाविशेषः मृदः एव अवस्थाविशेषः घटः तन्तोः एव अवस्थाविशेषः पटः पत्राणामेव अवस्थाविशेषः पुस्तकम् अवयवानामेव अवस्थाविशेषः शरीरं काचादीनां सामग्रीणामेव अवस्थाविशेषेण स्थितिः उपनेत्रम् तदेव वक्तुम् कारणात् कार्यम् अनन्यत् तदेव इदम् अतः उत्पत्तिविनाशादयः सतो द्रव्यस्य अवस्थाविशेषः उत्पत्त्याख्याम् अवस्थाम् उपयातस्य द्रव्यस्य तद्विरोध्यवस्थान्तरप्राप्तिः विनाशः इति उच्यते उत्पन्नः उत्पत्त्यवस्था नष्टा भवति चेत् नाम उत्पत्त्यवस्था गच्छति चेत् तदानीं विनाशः तन्तूनाम् ओतप्रोतरूपेण अवस्थाविशेषः पटः एतादृशव्यवस्था गच्छति चेत् तन्तुवस्था तदा कर्तितं भवति तदानीं तन्तुरूपेण अवस्थानं भवति तदानीं नष्टः घटः ध्वस्तो भवति पुनः मृदवस्थामेव प्राप्नोति तदानीं घटस्य विनाशः एवमेव खलु लोके वर्तते घटस्य विनाशावस्थायां पटः न भवति अथवा तन्तुवस्था न भवति घटस्य विनाशावस्था नाम घट अवयवानां विश्लेषो भवति चेत् पुनः पिण्डावस्था एव भवति नाम मृदवस्था एव भवति इत्यर्थः धावक्ति उत्पत्त्याख्याम्
अवस्था उपयातस्य द्रव्यस्य उत्पत्त्यवस्थां प्राप्तस्य द्रव्यस्य तद्विरोध्य अवस्थांतर प्राप्ति ही तद्विरोधी अवस्थांतरम का अवस्था अमृत अवस्था सही वो विनाश इत्युच्यते। पश्यन्तु मृदा कपालः कपालात् घटो भवति घटस्य नाशः नाम पुनः चूर्णावस्था नाम मृदवस्था एव। पत्राणि पत्राणां संयोगेन पुस्तकं भवति पुस्तकस्य विनाशः नाम पुनः पत्रावस्था एव। उत्पत्तौ ये अवयवाः आसन् तेषाम् अवयवानां विश्लेषः एव नाशः। मृद्रव्यस्य पिंडत्व घटत्व कपालत्व चूर्णादिवत् मृद्रव्यमेव पिंडरूपेण भवति तदेव घटो भवति सैव कपालो भवति सवे चूर्णो भवति। परिणामद्रव्यस्य परिणामिद्रव्यस्य परिणाम परंपरा अवर्जनीय यस्य परिणाम वर्तते तस्य परिणाम परंपरा अवर्जनीय भवत्येव। तत्र पूर्वावस्थस्य द्रव्यस्य उत्तरावस्था प्राप्तिः अवस्था प्राप्तिः विनाशः। पूर्वावस्थं द्रव्यं घटद्रव्यं तस्य उत्तरावस्था अवयविश्लेषावस्था कपालावस्था अथवा मृदवस्था अथवा मृच्चूर्णावस्था स एव नष्टः। तत्र पूर्वावस्थस्य द्रव्यस्य उत्तरस्था उत्तरावस्था प्राप्तिः विनाशः सवा सा एव तदवस्थस्य उत्पत्तिः। सा एव उत्पत्तिः अन्यत् किमपि नास्ति। एवम् उत्पत्तिविनाशाख्यपरिणामपरम्परा परिणामिनो द्रव्यस्य अपरिहार्या इति न शोचितुमर्हसि। पूर्वावस्थस्य द्रव्यस्य उत्तरावस्था प्राप्तिः एव विनाशः। एवम् उत्पत्तिविनाशाख्यपरिणामपरम्परा भवति। तत्र परिणामी द्रव्यम् परिणामी द्रव्यं परिणामकारणं तंतु पटश्चेत पटश्चेत तंतु घटश्चेत कपाल अथवा कपाल सा तदवस्थ से उत्पत्ति उत्पत्ति विनाशाख्य परिणाम परंपरा परिणामिनो द्रव्यस्य अपरिहार्या न तत्र संशोचितुमर्हति। एवञ्च उत्पत्तिविनाशाख्यपरिणामपरम्परा एतत् जातस्य ध्रुवः मृत्युः ध्रुवः एवं मृतस्य पुनः उत्पत्तिः अपि अनिवार्या। तावत् परिणामिनः द्रव्यस्य अपरिहार्या इति न तत्र शोचितुमर्हसि। परिणामस्तु अनिवार्यरूपेण भवति तद्भवत्येव तदाधारेणैव व्यवहारः अपि। अतः एषा अपरिहार्या इति न शोचितुमर्हसि। जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि। अथ अग्रे सतो अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तस्तत्र का परिदेवना।
हे भारत इति पुनः संबोध्य मुक्ति यानि इमानि द्रव्याणि भवता दृश्यमानानि वर्तते प्रपंचे तानि सर्वाण्यपि पूर्वम् अव्यक्त अवस्थायाम् आसन् एते पूर्वं नासन् नासन्निति न अपि तु आसन् कुत्र आसन् कारणे आसन् कथम् आसन् कारणावस्थायाम् आसन् कारणावस्थायां कथमासन् नामरूप विभाग अनर्हरूपेण आसन् नाम्ना विभागेन च इदम् इत्थम् एतावत् इति वक्तुम् अशक्यरूपेण आसन् पूर्वम् अव्यक्तरूपेण आसन् व्यक्तरूपेण नासन् मध्ये व्यक्तरूपेण भवति पुस्तकम् उपनेत्रं दूरवाणी चषकः इत्येवं रूपेण भवति अहं त्वं एषः परन्तु यदा च एतस्य कार्यस्य नाशो भवति तदानीं पुनः अव्यक्तसंज्ञामेव प्राप्नोति व्यक्तरूपेण केवलं मध्ये भवति अतः वदति अव्यक्त आदि एवञ्च अव्यक्त निधनम् निधनेपि अव्यक्तरूपेण आदावपि अव्यक्तरूपेण परन्तु मध्ये व्यक्तम् अतः हे अर्जुन तत्र का परिदेवना किमर्थम् एतस्मिन् विषये शोकं करोति पूर्वमपि त्वं कारणे आसीत् अग्रेपि त्वं कारणे भविष्यसि परन्तु मध्ये केवलम् एतादृश मांसशोणितशरीरसम्बन्धेन किमपि अत्रत्यन्तत्वं इति मत्वा व्यक्तरूपेण दृश्यते इति मत्वा तद्विषये शोकः किमर्थः शोकः न कार्यः खलु इत्युपपादयति पुनः सतो द्रव्यस्य पूर्वावस्था विरोध्यवस्थान्तरप्राप्तिः प्राप्तिदर्शनेन यः अल्पीयान् शोकः सोऽपि मनुष्यादिभूतेषु न सम्भवति पूर्वं सत् सदैव इदानीं कार्ये वर्तते सतः एव पूर्वावस्था विरोध्यवस्था इति चेत् कार्यावस्था तन्तोः एव पटरूपेण अवस्था अतः अत्र पूर्वं तदेव अत्र अस्ति अतः किञ्चित् शोको वर्तते परन्तु अहं त्वम् एते सर्वेपि पूर्वमपि नासन् नासन्निति न अग्रेपि नासन्निति न तत्रापि आस्म अग्रेपि भविष्यामः परन्तु पूर्वम् अपि अव्यक्तरूपेण आस्म इदानीमपि अग्रे भविष्यति अपि अव्यक्तरूपेण भवामः केवलं मध्ये एव व्यक्ताः भवामः अतः परिदेवना मास्तु शोको मास्तु शोकं परित्यज इति त्वं युद्धार्थं नोदयति योऽयमल्पीयान् शोकः कार्येषु भवति घटपटादि कार्यादि आलोकनेन यतो हि विद्यमानः मृत्पिण्डः एव घटे दृश्यते घटः एव पुनः नाशावस्थायां मृदवस्थां प्राप्नोति इति एवं तन्तुः एव पटरूपतां प्राप्नोति तन्तुः पटे अस्त्येव पुनः तन्तुरूपतां प्राप्नोति चेत् पटः नष्टो भवति एतत्तु अचेतनद्रव्येषु एवं रूपेण अवलोकयति एतत्तु परन्तु
मनुष्यरूपेण विद्यमानेषु अस्मासु पूर्वमपि वयं न आस्म अग्रेपि न भविष्यामः नाम पूर्वं कारणरूपेण आस्म अग्रेपि पुनः कारणरूपेण भवामः पूर्वमपि अस्मत्कृते किमपि नाम रूपं नासीत् अग्रेपि अस्मत्कृते नाम रूपं किमपि न भविष्यति मध्ये केवलम् अस्मत्कृते नाम रूपं सर्वम् इदानीं केवलं त्वत्कृते अर्जुनः इति नाम एवं धनुर्धारिरूपेण त्वत्कृते एवं रूपेण एकं रूपं केवलम् इदानीम् अतः अत्र परिदेवना मास्तु शोकः मास्तु इत्येव उपदिशति मनुष्यादिभूतानि सन्त्येव मनुष्यादिभूतानि सन्त्येव द्रव्याणि अनुपलब्धपूर्वावस्थानि उपलब्धमनुष्यत्वादि मध्यमावस्थानि अनुपलब्धोत्तरावस्थानि स्वेषु स्वभावेषु वर्तन्ते इति न तत्र परिदेवनानिमित्तमस्ति मनुष्यादिरूपेण परिदृश्यमानानि इमानि भूतानि इदानीं मनुष्यरूपेण मनुष्यादिभूतानि सन्त्येव द्रव्याणि पूर्वं मनुष्यरूपेण उपलब्धिरासीद्वा इति चेत् न मनुष्यरूपेण अनुपलब्धपूर्वावस्थानि पूर्वावस्थायां मनुष्यरूपेण उपलब्धिरपि नासीत् इदानीं केवलम् उपलब्धिः मनुष्यत्वादिरूपेण कदा मध्यमावस्थायाम् अतः वदति अनु उपलब्धमनुष्यत्वादि मध्यमावस्थानि कानि भूतानि सर्वाण्यपि अनुपलब्धमनुष्यत्वादिभूतानि अग्रेपि पुनः अनुपलब्ध भविष्यत् मनुष्यत्वादीनि मध्ये केवलम् उपलब्धमनुष्यत्वादीनि मध्यमावस्थानि इत्यर्थः अतः वदति अग्रेपि भविष्यति अपि अनुपलब्ध उत्तरावस्थानि एवं रूपेण विद्यमानानि इमानि भूतानि स्वेषु स्वभावेषु वर्तन्ते स्वेषु स्वभावेषु कारणेषु तेषु वर्तन्ते एतेषां भूतानां स्वभावः एषः पूर्वोऽपि प्रकाशः न अग्रेपि प्रकाशः न भविष्यति केवलम् इदानीं प्रकाशः अतः एतत् स्वभावरूपेण विद्यमानेषु एतेषु मनुष्यादिस्वरूपेषु किमर्थं परिवेदन तेऽपि धार्तराष्ट्राः पूर्वम् एतन्नाम्ना एतत् स्वरूपेण न आसन् अग्रेपि एतन्नाम्ना एतत् स्वरूपेण न भविष्यन्ति केवलमिदानीम् एतन्नाम्ना एतद्रूपेण वर्तन्ते अतः मनुष्यत्वादिभूतान्यपि यद् अनुपलब्धपूर्वावस्थानि अनुपलब्धोत्तरावस्थानि केवलम् उपलब्धमध्यमावस्थानि अतः तत्र परिदेवनायाः निमित्तं किं शोकस्य निमित्तं किं शोकस्य स्थानमेव नास्ति अत्र शोकं नकारी शोको नकार्यः शोकनिमित्तं न अस्ति अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना एवं पुनः इदानीं पुनः
एवं शरीरात्मवादेपि नास्ति शोकनिमित्तम् इति उक्त्वा शरीरातिरिक्तः आश्चर्यस्वरूपः आत्मनिद्रष्टा वक्ता श्रोता श्रवणायत्तात्मनिश्चयः च दुर्लभः इत्याह। यदि देहः एव आत्मा एतस्मिन् देहे तु कथमपि शोकस्य अवसरः नास्ति, तर्हि आत्मविषये शोकं कुर्मो वा इति चेत् पूर्वमपि एकवारमुक्तं स तु नित्य एव। नित्यत्वात् आत्मा अपि न शोकस्थानम् इत्युक्तम्। शरीर अतिरिक्तरूपेण विद्यमानः अयम् आत्मा आत्मा एव इदानीं सृष्ट्यवस्थायां पश्यति, शृणोति, जागृति, करोति, युद्धादिकमपि अनुतिष्ठति, सर्वम् एतस्मिन्नेव खलु। अतः शरीरात् भिन्नः कश्चिद् वर्तते स एव आत्मा। आत्मनः नित्यत्वात् अयम् आत्मा इदानीम् उत्पन्नः नष्टो भवति खलु इति दृष्ट्या तद्विषये शोकादिकं भवितुमर्हति खलु इति कदाचित् शोकः भवितुमर्हति। अतः श्रवणस्य आधाररूपेण आश्रयरूपेण दर्शनस्य आश्रयरूपेण अयमात्मा कश्चित् आश्चर्यरूपेण परिदृश्यमानः उपलभ्यमानः वर्तते। तद्विषये तु चिन्तनीयमेव खलु। अतः तदपि उपादाय एतत् कृते उपदिशति। एषः आत्मा आश्चर्यवत् पश्यति, एनम् आश्चर्यवत् कश्चित् पश्यति, एनम् आश्चर्यवत् कश्चित् वदति, अन्यः कश्चित् आश्चर्यवत् एनं शृणोति, श्रुत्वापि अन्यः कश्चित् न किञ्चिदपि वेद, एनं न वेद। शरीरात् अतिरिक्तरूपेण कश्चिदात्मा वर्तते इति कः जानाति? किं लोके विद्यमानाः सर्वेपि अवगन्तुं प्रभवन्ति, अवगन्तुं ज्ञातुं प्रभवन्ति वा? न प्रभवन्ति। ये परम् आत्म अनात्मविवेकिनः तद्विषये प्रवृत्ताः भवन्ति ते एव जानन्ति, सर्वे तु न। ये परं ज्ञातुं प्रवृत्ताः भवन्ति तेपि ओहो सत्यं सत्यम् अयम् आत्मा शरीरात् अतिरिक्तः कश्चित् वर्तते इति एनं पश्यन्ति, आश्चर्यवत् तदपि।
कश्चित पश्यत्। कश्चित आश्चर्यवत एनम वदति, अन्य कश्चित, अन्य कश्चित आश्चर्यवत वदति। एतत् अत्यन्तम् आश्चर्यं, पश्यन्तु एषः आत्मा एतस्मात् शरीरात् सर्वथा भिन्नः इति। कथं भिन्नः इति चेत्, एषः एतत् शरीरं यद्वर्तते तत् अनित्यम्, एषः आत्मा नित्यः, विद्यमानेन एषः एतत् शरीरं नष्टं भवति चेदपि एषः आत्मा अग्रे अन्यत्र कुत्रापि जन्म प्राप्नोति इत्यादिकं किमपि प्रमाणादिकम् उपादाय वक्ति चेत्, ओहो एवं वा, एवं वा इति आश्चर्यवत् शृणोति। सत्यं सत्यम्, एतत् महदाश्चर्यम् इति शृणोति। श्रवणमपि बहवः कुर्वन्ति, बहवः कुर्वन्ति चेदपि वक्तारः बहु वदन्ति, श्रोतारः अपि केचन एव शृण्वन्ति, ये परं श्रवणं कुर्वन्ति श्रुतानां मध्ये अपि कश्चित् कदाचित् ओहो एतादृशमिदं तत्त्वम् इत्येवं रूपेण ज्ञातुं प्रभवति, नाम अवगच्छति इत्यर्थः। सर्वेपि नावगच्छन्ति इति, एनं श्रुत्वा अपि कश्चित् न वेद। आत्मतत्त्वस्य शरीरात् अतिरिक्तत्वेन रूपेण द्रष्टारः एव अल्पाः, द्रष्टॄणां मध्ये अवगत्य ये परम् एतद्विषयकम् उपपादनं कुर्वन्ति तेऽपि अत्यल्पाः। उपपादनं यत् कृतं तत् स्पष्टरूपेण इदमित्थम् एतावत् इत्येवं रूपेण अवगन्तुं श्रोतुं समर्थाः ये वर्तन्ते ते ततोऽपि अल्पाः। श्रुत्वा अपि ये जानन्ति ते कदाचित् कुत्रचित् भवेयुः, अथवा स्वायः प्रायः न भवेयुरेव इति। एनं कश्चित् न वेद, एवम् उक्तस्वभावं स्वेतर समस्तवस्तु विसजातीयतया आश्चर्यवत् अवस्थितम्, अनन्तेषु जन्तुषु महता तपसा क्षीणपापः उपचितपुण्यः कश्चित् पश्यति। उक्तस्वभावम्, एषः पूर्वम् अव्यक्तः इदानीं व्यक्तः अग्रे पुनः अव्यक्तो भवति, एते आत्मानः सर्वेपि नित्याः एव, पूर्वम् आसन् एते आत्मानः इदानीमपि वर्तन्ते, अग्रेपि एते नित्याः भविष्यन्ति इत्यादिरूपेण आत्मतत्त्वविषये यदद्यावधि पूर्वमपि उपदिष्टम् एतत् सर्वमपि उक्तस्वभावं एनम् आत्मानं कथं चेतनाचेतनापेक्षयापि सर्वथा भिन्नं समस्तवस्तु विसजातीयं परिदृश्यमाननिखिल अचेतनतत्त्वापेक्षयापि सर्वथा भिन्नं एनं ज्ञानस्वरूपम् आत्मानं ज्ञानगुणकं जीवात्मानं एनम् अवगन्तुं श्रोतुम् आश्चर्यवत् अवस्थितम् एनम् अनन्तेषु जन्तुषु
सर्वेष्वपि प्राणीषु प्राणिमात्रेष्वपि ज्ञायते सर्वेपि न अवगन्तुं प्रवृत्ताः भवन्ति द्रष्टुं क्षीणपापाः एव उपचितपुण्याः एव तथाविधं पश्यति अरे उपचितपुण्याः प्राप्तपुण्याः एव केचन एव एतेषु जन्तुषु सर्वेष्वपि अरे आत्मानः अन्ये एतेषां शरीरादिकं यत् पाञ्चभौतिकम् उपलब्धं तत् सर्वथा भिन्नम् इति केचन एव जानीयुः केचन एव पश्यन्ति तथाविधः कश्चित् परस्मै वदति एतादृशं साक्षात्कारम् अवाप्नोति अवाप्य कश्चिदेव नाम शते एकांशेन कश्चिदेव शृणोति कश्चित् वदति एवं कश्चिदेव शृणोति बहवः एतत् सर्वमपि उभयं भिन्नम् आत्मा अतिरिक्तः तदीयं स्वरूपम् एतादृशम् इति उपदेशं कुर्वन्ति चेदपि एतादृशम् उपदेशं श्रोतुं सिद्धाः कियन्तः भवेयुः अत्यल्पाः कश्चिदेव शृणोति सर्वे न शृण्वन्ति आत्मतत्त्वोपदेशं कर्तुं कियन्तः जनाः इदानीं कथाकाराः व्याख्यातारः वेदान्तिनः बहवः वर्तन्ते परन्तु कश्चिदेव शृणोति एकांशेन शृण्वन्ति इत्यर्थः श्रोतुम् उपविष्टेष्वपि बहुषु कश्चिदेव जानाति अथवा जानाति वा न वा तदपि वक्तुं शक्यते श्रुत्वा अपि एनं यथावत् एनम् आत्मानम् एतादृशमेव इदमात्मतत्त्वम् इति तत्त्वतः वेद न कश्चित् श्रुत्वा अपि कश्चित् न वेद कश्चिद् वेत्ति वा न वा अतः अन्ततो गत्वा न वेद आत्मतत्त्वविषये बहु शृणुमः चेदपि तद्विषयकं वेदनं पूर्णं न भवति अतः तत्त्वतः न कश्चित् वेद चकारात् दष्टृवक्तृश्रोतुषु अपि तत्त्वतो दर्शनं तत्त्वतो वचनं तत्त्वतो श्रवणं दुर्लभम् इति उक्तं भवति एवञ्च तत्त्वतः दर्शनमपि बहवः कर्तुं न शक्नुवन्ति तत्त्वतः श्रवणं ततोऽप्यल्पं तत्त्वतः उक्तस्य तस्य कथनं दृष्टस्य तदपि अत्यल्पम् एवञ्च श्रुतानां मध्ये अवगमनं तत्त्वतः यद्वर्तते तत् सर्वथा अल्पं तत्त्वतः वेदनं सर्वथा अल्पं तत्त्वतः वेदनं ज्ञानम् अथवा तत्त्वतः ज्ञान अनुसरण अनुसारि अनुसन्धानं नाम ध्यानं तद्विषयकम् अनुध्यानं तत्तु सर्वथा दुर्लभं न भवत्येव तत्त्वतः श्रवणमपि दुर्लभं तत्त्वतः दर्शनमपि दुर्लभं निखिलमपि दुर्लभम् इत्यर्थः आश्चर्यवत् पश्यति कश्चिदेनमाश्चर्यवत् वदति तथैव चान्यः आश्चर्यवच्चैनमन्यशृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देही नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि तत्त्वं शोचितुमर्हसि हे भारत देहे यते अयं देही नित्यम् अवध्यः सर्वस्य देहे अयं देही नित्यम् अवध्यः सर्वस्य देवतिर्यं मनुष्यस्थावररूपेण विद्यमानानां सर्वेषामपि देहे देहे वध्यमाने सति
देहः अयम् देही अयम् अवध्यः देहः अयम् वध्यमानो भवति चेदपि देही तु अवध्यः कुतः सः नित्यः देही आत्मा यावन्तः देहाः अत्र वर्तन्ते धार्तराष्ट्राणां बहूनां तत्र सर्वत्रापि देहिनः वर्तन्ते एतेषु कुटुम्बिजनेषु देहेषु योऽयं देही वर्तते आत्मा सः अवध्यः सः वधयोग्यो न भवति भवत्पक्षे वा भवेत् तत्पक्षे वा भवेत् सर्वत्रापि देही तु अवध्ये एव सर्वस्य देहे अयं देही अवध्यः तस्मात् कारणात् भूतानां विषये एतेषां प्राणिजातस्य विषये सर्वेषां विषये प्रपञ्चविषये एव शोचितुं नार्हसि प्रपञ्चान्तर्गताः एव इमे दातराः दातराष्ट्राः त्वत्सम्बन्धिनः तेषां विषयेपि शोकः मा भवेत् शोकं माकार्षीः इति वक्ति सर्वस्य देवादिदेहिनो देहे देवादिदेहिनः देहे मध्यमाने अपि देहिनां देहः नष्टो भवति चेदपि अयं देही नित्यम् अवध्यः मन्तव्यः देही तु आत्मा नित्यम् अवध्यः तस्मात् सर्वाणि देवादिस्थावरान्तानि भूतानि देवादिस्थावरान्तानि सर्वाण्यपि भूतानि विषमाकाराणि विभिन्नाकाराणि अपि उक्तेन स्वभावेन स्वभावतः सर्वाणि देवादिस्थावरान्तानि भूतानि सर्वाणि अपि पुरतः परिदृश्यमानि प्रपञ्चे विद्यमानानि सर्वाण्यपि विषम आकाराणि भिन्नभिन्न आकाराणि एकः मनुष्यरूपेण अपरः सरीसृपरूपेण अपरः पक्षिरूपेण अन्यत् किमपि अन्यान्यरूपेण स्थावररूपेण कश्चित् भवनरूपेण कश्चित् वृक्षरूपेण अपरम् एवं भिन्नभिन्नरूपेण भवति विषम आकाराणि तथापि उक्तेन स्वभावेन स्वरूपतः समानानि उक्तेन स्वभावेन स्वरूपतः इमानि सर्वाण्यपि समानानि नित्यानि केन ज्ञानस्वरूपेण इत्यर्थः कानि आत्मस्वरूपेण इत्यर्थः इमानि सर्वाण्यपि आत्मस्वरूपेण सर्वाण्यपि नित्यान्येव समानानि इत्यर्थः देहे एव विषमता देहगतञ्च वैषम्यम् अनित्यत्वम् ततो देवादीनि सर्वाणि भूतानि उद्दिश्य अतः ततो हेतोः वैषम्यं तु अस्ति भूतजातानां मध्ये सर्वाण्यपि कारणावस्थया नित्यान्येव कार्यावस्थायामेव एवं रूपेण अनित्यरूपेण भाति देहे अनित्यत्वं देहीति पश्यामः चेत् तत्र तु नित्यत्वमेव ततो देवादीनि सर्वाणि भूतानि उद्दिश्य न शोचितुमर्हसि न केवलं भीष्मादीन् प्रति स
सामान्य भूत सामान्य विषये एव शोचितुं नार्हसि। अथा वक्ति शोकस्थानमेव नास्ति अत्र एकरीत्या एतेषां विषये शोको न कार्यः तथापि एते सर्वेपि देवादयः देवादिरूपेण सर्वाणि भूतानि उद्दिश्य त्वं शोचितुं न अर्हसि इत्यर्थः। अतः इदं शोकस्थानं नास्ति, शोकं मा कुरुष्व परित्यजतत् युद्धाय सन्नद्धो भव इत्युपदिशति। देही नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि।